तामर शिरस्तटे रत्न दीप्ति तोया विभासि चरणा भुजयुग्ममीसम् अरिहन्ते मुन्नते पदे पदे माभिनामे तन्मूर्ति शोधदभिषेक विधिं करेसि। अथ पौराणिक देवंदनायाम पूर्वाचार्य कमण सकल छार्थम भाव पूजा बंदना स्तव समेतम श्री पंच महागुरुभक्ति पुरस्सर कायोत्सर्गम कुर्वेहम। 9 बार नमोकार करें। तरा प्रतिमा जिनस्य संस्नापयन्ति पुरहूत मुखादयष्टा सद्भाव लब्धि समय आदि निमित्त योगा तत्वैव मुज्ज्वल धिया कुसुमं छिपामि दिव्य पुष्पांजलि छिपामि। श्रीकार लिखें, तीनों स्वर्ण मुकुट वाले हाथों में श्री उठाएं चंदन, वहाँ श्री रखा लिखा है, हाथ लगाएं एक दूसरे को। श्रीपीठ क्लप्ते विषदाक्षतोदयी श्री प्रस्तरे पूर्ण शशांक कल्पयी श्रीवर्त के चंद्रमसी वार्तां सत्यापयन्ती श्रियां लिखामि। ओम ह्रीं अर्हं श्रीकार लेखनं करोमि। निवं कम्रं पावनं पुण्यकारणं स्थापयामि परं पीठं जनस्मनाय भक्तिता। ओम ह्रीं श्री पीठ स्थापनं करोमि। जिसने के अमर सुधर पण पीठ कुंभ ताल ध्वजा तप निवारक भूषिताग्रे वर्धसे नंद जय पाठे पदाभिलिभि सिंहासने जिन भवन्ते माहं श्रयामि। विश्वादिषु वीरान्तान् जन्मप्तौ जिनचर्चितान् स्थापयामि अभिषेकाय भक्त्या पीठे महोत्सव। ओम ह्रीं श्री धरनाथ भगवान पांडुकशिला पीठे सिंहासने तिष्ठ तिष्ठ तिष्ठ। हे भगवान नमोस्तु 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 भगवान। परिवर्य विधौ सुरेन्द्र क्षीराब्धिवारिभिरपुरय दुग्धकुम्भं तास्यां दृशानिव विभावयथार्णीयान् संस्थापयि कुसुमचन्दन भूषिताग्रान् शातकुम्भी कुम्भोधान् क्षीराब्धिस्तुय पूरितान् स्थापयामि जिनस्नाने चन्दनादि सुचर्चितान्। ओम ह्रीं चतुष्कोणेषु चतुष्कलश स्थापनं करोमि। अर्घ लें आप लोग खड़े एक दूसरे को। आनंद निर्भर शुरे परमादिगानै वादित्रे पूरे जयेश कला प्रशस्तै उद्गीयमान जगति पति कीर्ति में नाम पीठस्थलीं वसुविधार चरयोल्लसामि। ओम ह्रीं पीठिताय जिनाय अर्घं निर्पामते स्वाहा। वंदे निगडैरपि तप्त गत्वापि भक्ति वशदा परमादिदेव त्वं सीय कल्मष गणोन्मथनाय देव शुद्धोदके रभिनयामि महाभिषेकम्। ओम ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमो रते भगवते श्रीमते पवित्र तल जलमिति स्वाहा। तीर्थोत्तम वै नीरै क्षीरवादिरूपकै स्नप्यामि सुजन्माप्तान् सर्वार्थ सिद्धितान्। ओम ह्रीं श्री विश्वादि वीरान्तान् जल निस्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरान्तान् जल निस्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतांजलि स्नापमिते स्वाहा। रकीं श्री विश्वादि वीरांतांजलि स्नापमिति स्वाहा। ओम ह्रीं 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 श्री विश्वादि वीरांतांजलि स्नापमिते स्वाहा। रघुवननाथं तव जिनेन्द्रं सुरेन्द्रै रविशमाप्तं स्नातकं स्नाप्य यद्विश्वाराविन्दुना प्रधातु भुक्ति सन्मुक्ति लक्ष्मी। ओम ह्रीं श्री विश्वादि वीरांतांजलि स्नापमिति स्वाहा। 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 ओम ह्रीं श्री विश्वादि वीरांतांजलि स्नापमिते स्वाहा। युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं सुगंधित बपु विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं स्वेद्रहित विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं मलमूत्रहित विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं हितमित वचन सहित विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं अतुलबल विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं श्वेत रक्त विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं अष्टाधिक सहत लक्षण विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं सम चतुस्संस्थान विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं वज्रवृषभ नारसहनन विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं सुविक्षता विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं आकाश गमन विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं चतुर्मुख विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं दया दृष्टि विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं उपसर्ग रहित विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं कमलाहार रहित विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं संपूर्ण कला विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं नक्केश वृद्धि रहित विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं अपलक दृष्टि विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं छाया रहित विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं सर्वभाषा विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं मैत्री भाव विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं दिशा निर्मलता विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं निर्मल आकाश विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं सर्व ऋतु फलित विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं निर्मल भूमि विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं स्वर्ण कमल ओम ह्रीं स्वर्ण कमल विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं सुगंधित पवन विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं जयध्वनि विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं गंधोदक वृष्टि विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं कंटक भूरहित विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं पंच आश्चर्य विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं धर्म चक्र विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं अष्टमंगल विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं अशोक वृक्ष विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीमरं सिंहासन विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। षष्ठी चामर विशेषण युक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्नामति स्वाहा। ओम ह्रीं अरं छत्रत्रय विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं दुंदुभि विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं पुष्प वृष्टि विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं भामंडल विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं दिव्य ध्वनि विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अनंत ज्ञान विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अनंत दर्शन विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अनंत सुख विशेषणयुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अनंत बल युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं मन प्रज्ञान बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं केवल ज्ञान बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं बीज बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं कोष्ठ बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं पदानुषाण्य बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं सभिन्न स्रोतत्व बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं दूर स्वादित्य बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं दूर स्पर्शत्व बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं दूर घ्राणत्व बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं दूरदर्शित्व बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं दूर श्रवणत्व बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं दूरदश पूर्वित्व बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं चतुर्दश पूर्वित्व बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं अष्टांग महानिमित्त बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं प्रज्ञाश्रमण बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं प्रत्येक बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं बाधित्य बुद्धिरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अणिमा विक्रियारिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं महिमा विक्रियारिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं लघिमा विक्रियारिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं गरिमा विक्रियारिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं प्राप्ति विक्रियारिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं पराक्रम विक्रियारिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं ईशत्व विक्रियारिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं भाष्यत्व विक्रियारिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। आगे अरं अप्रतिघात विक्रियारिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अंतर्ध्यान विक्रियारिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं कामरूप विक्रियारिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं नवस्लग्गमिचाणिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं जलचारण क्रियारिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं जंघाचारण क्रियारिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं फल पुष्पत्रचाणिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अग्निधूम चारण क्रियारिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं मेघधाराचारणिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं तंतुचारणिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं ज्योतिषचारणिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं मरुच्चारण क्रियारिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं उग्रतपरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं दीप्ततपरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं तप्त तपरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं महातपरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं घोर तपरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं घोर पराक्रम तपरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अघोर ब्रह्मचर्य तपरिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं मनवचन कायत्र योग श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं आमूर्ष औषधियुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं छल औषधियुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं जल औषधियुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं मल्ल औषधियुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं विपुरुष औषधियुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं सर्व औषधियुक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं मुख निर्विसृद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं दृष्टि निर्विसृद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं आसी विसृद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं दृष्टि विसृद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं क्षीर स्राविरसिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं मधुस्राविरसिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। ओम ह्रीं अरं सर्पी स्राविरसिद्युक्त श्री मनीष्वितनाथ जिनेन्द्राय नमः। जलस्मयामति स्वाहा। दो कलश अंतिम। ओम ह्रीं अरमक्षीण महालसृद्धियुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्प्यामति स्वाहा। ओम ह्रीं अरमक्षीण महालयऋद्धियुक्त श्री मुनिश्वितनाथ जिनेन्द्राय नमः। जलस्प्यामति स्वाहा। वहीं खड़े रहो आप, नीचे वाले हारा प्रारंभते। सुनील फोटो ले लेना जरा इनको। अरहं वं मम हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावै द्रावै नमोरिति भगवते श्रीमते। ओम ह्रीं क्रौं मं पापं खंडे खंडे जय जय दय दय पच पच पाचे पाचे। ओम नमो अरहं झं झीं छीं हं शा झं वं ह्रा या शा छां छीं छूं छे छै छौं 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 छं छा छीं ह्रां ह्रीं ह्रूं ह्रे ह्रौं ह्रों ह्रों ह्रं ह्रा ध्रां ध्रीं द्रावै द्रावै नमो हृति भगवते श्रीमते। ठाठ अस्माकं परम पूज्य आचार्य भगवंत संत श्रमणी गुरुवर विद्यासागर जी महाराज के आचार्य पदरोहण मंगलमय भगवान समस्त आचार्य भगवान के चरणों में बारंबार नमोस्त करते हैं। श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु सहायवस्माकं कार्यसिद्ध्यार्थं सर्वविवार्थं श्रीमद् भगवत रस रबक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमान पंकज जी श्रीमती सीमा जी विवाह की 25वीं वर्षगांठ की मंगलमय सुख शांति समृद्धि आरोग्यता की मंगल दक्ष जी खुशी जी शिल्पा जी सम्यक जी राशि जी पवन जी मनीष जी समस्त बड़ौद बागपत निवासना परेशान श्रेष्ठ श्रीमती दर्शन माला जी जैन आरोग्यार्थ स्वास्थ्य लाभार्थम श्रेष्ठ श्रीमान यशवीर जी सिंह जी श्रीमती सीमा जी जैन प्रशांत जी छवि जी सृष्टि के शुभ मंगल हेतु मंगलमय शुभकामना दिल्ली निवासना श्रेष्ठ श्रीमती विद्या देवी जी जैन श्रीमान राजेंद्र जी श्रीमती सरिता जी मयूर जी श्रीमती आयुषी जी मयंक जी प्रिंस को जन्मदिन की बहुत बहुत मंगलमय शुभकामना सुख शांति समृद्धि आरोग्यता वाणी जैन इंदौर निवासना पूरे परिवार के लिए शुभकामना श्रावक आदि जैन विवेक जैन आभार में सफलता हेतु अहमदाबाद की मंगलमय शुभकामना श्रेष्ठ अनिल जी श्रीमती स्नेहलता जी शुभम जी जिगीसा जी संस्कार जी परी जी काव्यांशी जी कुंभराज निवासना पूरे परिवार के लिए शुभकामना श्रेष्ठ श्रीमती लक्ष्मी जी सौरभ जी सिम्मी जी अभिधन जी शोभित जी साकेत जी मनीष जी शालिनी जी अंजित जी स्वाति जी भोपाल निवासना पूरे परिवार के लिए शुभकामना श्रेष्ठ अमित जी श्रीमती वर्षा जी शशांक जी श्रीमती ऋचा जी अरंजय जी समस्त परिवार मेरठ निवासना श्रेष्ठ सुरेंद्र जी शकुन जी बसंत जी रुचि जी अजीता जी अनंत जी समस्त मुंबई परिवार के लिए मंगल शुभकामना श्रेष्ठी श्री रमेश संजय श्रीमती कमला जी अभिषेक जी आसन दीपिका जी सचिन जी स्वाति सानवी जी समस्त राव का परिवार चेन्नई निवासना श्रेष्ठ doctor Asha ji doctor Amit ji doctor Dilip ji doctor Ekta ji Divyan ji Tanisha ji Giridih Jharkhand निवास तान्या जैन को जन्मदिन पुत्री विनीत जैन रचना जैन दादी कविता जी जैन समस्त परिवार गुणगांव निवासना पुष्पा जी बढ़ जाते समस्त परिवार से मुसुमा जी मोनिका जी लोकन जी समस्त सौरावगी मोहल्ला अजमेर निवासना डॉक्टर आशा जी डॉक्टर अमित जी दिलीप जी एकांत दिव्यांश धनिषा समस्त झारखंड परिवार के लिए बहुत बहुत मंगलमय शुभकामना स्मृति आलोक जी जैन लखनऊ निवासना पूरे परिवार शुभकामना श्रेष्ठ श्रीमान सुशीलाबाई जी अजय कुमार जी अरुण जी अनिल जी आनंद जी श्रीमती साधना जी अनमोल जी अंजलि जी परी जी साइकिल वाले परिवार ललितपुर निवासना पूरे परिवार के लिए शुभकामना श्री शांति भट्टारक पान प्रसादा सद्धर्म श्री वल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु सद्धर्म स्वशिष्य परसवर्गा परिसंतुना ओम विश्वाद श्री वर्धमान पर्यंता चतुर्विंशति अरंतो भगवंता सर्वज्ञा परमंगल नाम दया समस्त शांतिहारा परिवार इमत्रचा सिद्धिं तन्वन्तु सद्धर्म कार्यमत्रचा सिद्धिं प्रच्छन्तुना ओम नमो हृते भगवते श्रीमते श्रीमत्पास्थितंकराय श्रीमद्रत्नतरूपाय दिव्य तेजमूर्तये प्रभा मंडन मंडिताय द्वादश गण सहिताय अनिल चतुष्टय सहिताय शमोसरण केवल ज्ञान लक्ष्मी शोभिताय अष्टादशोसरिताय षट्चत्वारि गुण सहिताय परमेष्टि परम पवित्राय सम्यक ज्ञान स्वयं वे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोकमय व्याप्त अनंत संसार चक्र परिमर्दना अनंत ज्ञान दर्शन भी सुखदाय त्रिलोक वसंकराय सत्य ज्ञानाय ब्रह्मण भरत फणामंडल मंडिताय। ऋषि आर्यिका श्रावक श्राविका प्रमुख चतुर्संग उपसर्ग विनाशनाय घाति कर्म छंकराय अजराय अस्माकम श्रावक श्रेष्ठ पंकज जी श्रीमती सीमा जी विवाह की 25वीं वर्षगांठ की मंगलमय शुभकामना। दक्ष जी खुशी जी शिल्पा जी सम्यक जी राशि जी पवन जी मनीष जी समस्त बड़ौद बागपत परिवार शुभकामना। श्रेष्ठ श्रीमती दर्शन माला जी जैन स्वास्थ्य लाभार्थम आरोग्यार्थम श्रीमान यशवीर सिंह जी श्रीमती सीमा जी प्रशांत जी छवि जी सृष्टि जी शुभ मंगल हेतु मंगल दिल्ली निवासना पूरे शुभ शांति की मंगल कामना। श्रेष्ठी श्रीमती विद्या देवी जी श्रीमान राजेंद्र जी सरिता जी मयूर जी आयुषी जी मयंक जी प्रिंस जी को जन्मदिन की मंगल सेवा। वाणी जी समझ काव्यांशी जी कुमराजपुर वाणी जी इंदौर पर अनिल जी श्रीमती स्नेहलता जी शुभम जी जिगीषा संस्कार जी काव्यांशी जी कुमराज पर शुभकामना। आदि जी विवेक जी की समस्त परिवार अहमदाबाद के लिए बहुत बहुत मंगलमय शुभकामना। श्रीमती लक्ष्मी जी सौरभ जी सिम्मी जी सबिधन जी शोभित जी साकेत जी मनीष जी शालिनी जी अंजलि जी साथी समस्त भोपाल परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्री व्याधिम घिनंतु व्याधिम घिनंतु व्याधिम घिनंतु श्री जिन अभिषमास्माकं सेवकानां सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमरते भगवते प्रक्षिणा से दुष्कर्मशाय दिव्य तेजोमूर्तये नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्न विनाशनाय सर्वगपत विनाशनाय सर्पर्क छत्रभद्र विनाशनाय सर्वरिष्ट शांतिकराय ओम ह्रां ह्रीं ह्रूं रघुरास्यौ नमः। मम सर्वविघ्न शांतिं कुरु कुरु मस तुष्टिं कुरु कुरु मस पुष्टिं कुरु कुरु स्वाहा। मम कामम रति कामम वलि कामम क्रोधम पापम वैरम च अग्नि वायु भयम सर्व शत्रु विघ्नम सर्वोपसर्गम सर्वविघ्नम राज भयम सर्व चोर दुष्ट भयम सर्व सिख सिंगादि भयम ग्रह भयम सर्व दोष व्याधिम डामरम च सर्व परमंत्रम सर्व आत्मघातम परघातम च सर्व शूल रोगम कुक्षि रोगम अक्षि रोगम शिरो रोगम जर रोगम हृदय रोगम मधु रोगम कर्ण रोगम फंगस रोगम कैंसर रोगम लंपी रोगम समस्त रोगम च नरमारेम सर गजस्सु गो महिष्मारेम सर्वास धान विचत गलपत्र पुष्प फल मारेम सर राष्ट्रमारेम सर क्रूर वैताल साकनी डाकनी भयानी सर वेदनियम सर मोहनियम सर वास्तमारेम अस्माकं श्रावक श्रेष्ठ श्रीमान पंकज जी श्रीमती सीमा जी विवाह वर्षगांठ की मंगलमय शुभकामना। 25वीं दक्ष जी खुशी जी शिल्पा जी सम्यक जी राशि पवन जी मनीष जी बड़ौद बागपत परिवार श्रीमती दर्शनमाला जी साधना श्रीमान यशवीर जी सिंह जी श्रीमती सीमा जी प्रशांत जी छवि जी सृष्टि जी शुभ मंगल हेतु सृष्टि के लिए बहुत बहुत मंगलमय शुभकामना। दिल्ली निवासना श्रेष्ठ श्रीमती विद्यादेवी जी राजन जी श्वेता जी मयूर जी आयुषी जी मयंक जी प्रिंस को जन्मदिन की मंगल वाणी जी इंदौर निवासना अनिल जी श्रीमती स्नेहता शुभम जी जिगीषा संस्कार जी काव्यांशी परी जी समस्त कुमराज परिवार आदि विवेक जैन बहुत बहुत मंगल शुभ अहमदाबाद निवासना। अशुभ करजन दुखानी अशुभ करजन दुखानी अशुभ करजन दुखानी दुष्टन कतान मंत्र तंत्र दृष्टि मिष्टि छल छिद्र दोषान सर्व दुष्ट देव दानव भी नन्हा सिंह अग्निकृत दोषान सरष्टकुली नागजनित विषभयानी सर स्थावर जंगम वृश्चिक सर्पाधिकृत दोषान सर सिंहकृत दोषान पर शत्रुमाटन विद्वेषन मोहन वशीकरण दोषान ओम ह्रीं अशुभ्य श्री दिगंबर जैन ज्ञानोदिति छित नारेलियस्य प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्वाण ज्ञान सनन संपन्नार्थम चक्रम विक्रम सत्य तेजो बल सौर वीर शांति पूरा पूरा सर जीवानंदनम सर जनानंदनम सर भव्यानंदनम सर गोकुलानंदनम सर राजानंदनम सर ग्राम नगर खेट करवट मट्टा पत्तन सम्मानंदनम सर्वानंदनम क्रो क्रो स्वाहा। यस सुखम त्रिशुलोकेशु व्याधि वृषम वर्जतम अभ्यम चैरुग शस्त्रस्तु विधेयते श्री शांतिरस्तु तथास्तु शिवमस्तु तथास्तु जयोस्तु तथास्तु नित्य आरोग्यमस्तु। अस्माकं समस्त शांतिधारा परिवार के लिए सुख शांति समृद्धि आरोग्यता की मंगलमय शुभकामना के साथ तुष्टिरस्तु तथास्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुल गोत्र धन धान्य सदा सन्तु सद्धर्म श्री बलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्रीं ऐं मनमस्य अवसनात् नमद्यानं ह्रौं सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मनमस्य अवसनात् विद्याणवृन्ताणं ह्रौं सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मनमस्य अवसनात् विद्याणवृन्ताणं ह्रौं सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मनमस्य अवसनात् विद्याणवृन्ताणं ह्रौं सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मनमस्य अवसनात् विद्याणवृन्ताणं ह्रौं सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मनमस्य अवसनात् विद्याणवृन्ताणं ह्रौं सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मनमस्य अवसनात् विद्याणवृन्ताणं ह्रौं सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं मरमस्य अर्चना विद्यान वृन्ताणां रं सर्वशान्तिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं मरमस्य अर्चना विद्यान वृन्ताणां रं सर्वशान्तिं कुरु कुरु स्वाहा। आयुर्विल्लिविलासं सकल सुखफलदल्पं धीरं वीरं सर्वक्षेत्रकीर्तिं सिद्धिं वृद्धिं समृद्धि प्रतिदुच्चै प्रतापं कान्तिं शान्तिं समाधि विर्तता जग्मामुत्मां शान्तिधारा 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 सम्पूजिकानां प्रतिपालकनतीन्द्र समान तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञ करोतु शान्ति भगवत् जिनेन्द्र करोतु शान्ति भगवत् जिनेन्द्र करोतु शान्ति भगवत् जिन शांतिनाथ मुनिश्रुतनाथ भगवान की जय। यहाँ जाओ। जी के चरणों में हम झुका रहे अपना माथा, जिनके जीवन की हर चर्या बन पड़ी स्वयं ही नवगाथा। जय नागम का वह सुधा कलश जो बिखराते हैं गली गली, जिनके दर्शन को पा करके खिलती मुरझाई हृदय कली। बाबों की निर्मल सरता में अवगाहन करने आया हूँ, मेरा सारा दुख दर्द हरो यह अर्घ भेंटने लाया हूँ। हे तपो मूर्ति हे आराधक हे योगीश्वर हे महासंत, है अरुण कामना देख सके युग युग तक आगामी बसंत। ओम ह्रूम श्री अष्टोत्तर सताचार्य संत श्रोमणी आचार्य गुरुवर श्री विद्यासागर महामनिंद्राय, जिनका की आचार्य पदरोहण समारोह है, तिनके चरण में ही से बारंबार नमोस्तु करते हुए जलादि अर्घम निर्पामते स्वाहा।